ॐ नमो नारायणाय भगवते वासुदेवाय श्रीगोविन्दाष्टकं सत्यं ज्ञानमनन्तं नित्यमनाकाशं परमाकाशं गोष्ठप्राङ्गणरिङ्खणलोलमनायासं परमायासं मायाकल्पितनानाकारमनाकारं भुवनाकारं क्षामानाथमनाथं प्रणमत गोविन्दं परमानन्दं मृत्स्नामत्सीहेतियशोदाताडनशैशवसन्त्रासम् व्यातवक्तलोका लोक चतुर्दशलोकालि लोकत्रयपुरूल लोकालोकमक लोकेशं परमेश प्रणमत गोविंदमुवीरघ्न क्षितिघ्न भवग्नम कवल्यम नवनीताहारनाहारम भुवनाहारम वैमल्यस्फुटचेतो वृत्तिशेषाभासमनाभासम शैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दं गोपालं प्रभुलीलाविग्रहगोपालं कुलगोपालं गोपीकेलनगोवर्धनधृतिलीलालितगोपालं गोभिर्निगदितगोविन्दस्फुटनामानं बहुनामानं गोपीगोचरदूरं प्रणमत गोविन्दं परमानन्दं गोपीमण्डलगोष्ठीभेदं भेदावस्तमभेदाभम् शश्वद्गोखुरनिर्दूतोद्गतधूलीधूसरसौभाग्यं श्रद्धा भक्तिगृहीतानन्दमचिन्त्यं चिन्तितसद्भावं चिन्तामणिमहिमानं प्रणमत गोविन्दं परमानन्दं स्नानव्याकुलयोषितवस्त्रमुपादायागमुपारूढं व्याजित्सन्ती रथदिग्वस्त्रा दातुमुपाकर्षन्तं ताः निर्दूतद्वयशोकविमोहं बुद्धं बुद्धेरन्तस्थम् सत्तामात्रशरीरम् प्रणमत गोविन्दम् परमानन्दम् कान्तम् कारणकारणमादिमनादिम् कालधनाभासम् कालिन्दीगतकालीयशिरसि सुनृत्यन्तम् मुहुरत्यन्तम् कालम् कालकलातीतम् कलिताशेषम् कलिदोषघ्नम् कालत्रय गतिहेतुम् प्रणमत गोविन्दम् परमानन्दम् बृन्दावनभुवि बृन्दारकगण बृन्दाराधितवन्देहम् कुन्धाबामलमन्दस्मेर सुधानन्दं सुहृदानन्दं वन्द्याशेषमहामुनिमानस वन्ध्यानन्दपदद्वन्द्वं वन्द्याशेषगुणाब्धिं प्रणमत गोविन्दं परमानन्दं गोविन्दाष्टकमेतदधीते गोविन्दार्पितचेतायः गोविन्दाच्युतमाधवविष्णो गोकुलनायिककृष्णेति गोविन्दाग्रिसरोजध्यानासुधा जलधौतसमस्ताघः गोविन्दं परमानन्दामृतमन्तस्तं सतमभ्येति ॐ नमो नारायणा भगवते वासुदेवाय